एकस्मिन् दिने भगवतः रमणमहर्षेः अनुयायिनः पर्यङ्के कोमलं क्षौमम् अकल्पयन्। एकस्मिन् पार्श्वे भगवतः रमणमहर्षेः कृते महत् उपधानं स्थापितम् आसीत्। तस्मै अवलम्बितुं पृष्ठतः अन्यद् उपधानं स्थापितम् आसीत्। तस्य पादे तृतीयम् उपधानं स्थापितम् आसीत्। एकस्मिन् दिने स्वस्य परिचारिकान् अवलोक्य भगवान् अवदत्, पश्येदं तल्पं कथं समन्तात् स्खलति। महता तल्पेन महर्षये सुखकरम् इति जनाः चिन्तयन्ति। तस्य उपरि विश्रान्तिम् अनुभवितुं न शक्यते। किमर्थम् इदं क्षौमम्? यदि अहं शिलापीठे उपविशामि तर्हि सुखकरम् अधिकम् आरामदायकं च स्यात्। शिलातल्पशयनेन स्वामी कष्टम् अनुभवति इति चिन्तयित्वा कस्यांश्चित् साधुकथायां जनाः एतादृशमेव कोलाहलम् अकुर्वन्। एकः भक्तः महर्षिणम् अपृच्छत्, भगवन्, का सा कथा यां त्वम् उद्दिशसि इति। तदा भगवान् कथां कथयितुम् आरब्धवान्। कस्मिंश्चित् वने कस्यचित् वृक्षस्य अधः कश्चन साधुः वसति स्म। सर्वदा तस्य समीपे पाषाणत्रयम् आसीत्। शयनकाले सः एकं शिलाखण्डं शिरसः अधः, अन्यं शिलाखण्डं कटिप्रदेशस्य अधः, तृतीयं च पादयोः अधः स्थापयित्वा इतोपि आस्तरणेन आत्मानम् आच्छादयति स्म। अतः तस्योपरि वर्षाकाले सर्पाणां, कृमिकीटकादीनां च प्रभावः न भवति स्म। आस्तरणस्य उपरि पतितं जलमपि अधः प्रवहति स्म। अतः सः सुष्ठु निद्राति स्म। उपवेशनकाले स पाषाणत्रयं सङ्घट्य तेषु सुखेनोपविशति स्म। कश्चन जनः तस्मै भोजनम् आनयति, सः खादति च स्म। तथा तस्य कापि चिन्ता नासीत्। एकदा मृगयार्थं समागतो कश्चन महीपतिः एतं साधुम् अपश्यत्। राजा अनुभूतवान् यत् कियत् दुःखं तस्य स्यात्। साधोः शरीरं शिलाशय्यायां कियन्तं क्लेशम् अनुभवेत्। अहं तं राजभवनं नीत्वा न्यूनातिन्यूनम् एकं वा दिनद्वयं वा आरामेण स्थापयिष्यामि इति मत्वा सः प्रासादं गत्वा सैनिकद्वयं प्रेषितवान्। इतोपि एकां शिबिकां, वाहकान् च प्रेषयित्वा साधुं सगौरवम् आनेतुम् आज्ञापितवान्। न चेदेव ते दण्डं प्राप्स्यन्ति इत्यपि उक्तवान्। ते साधुम् आगत्य राज्ञः आदेशं श्रावितवन्तः। तदा तैः सह गन्तुं साधुः नाङ्गीकृतवान्। भटाः साधुम् अवदन्, यदि वयं त्वया सह राज्यं प्रति न गच्छेम तर्हि राजा अस्मान् निश्चयेन दण्डयति। सः स्वस्य कारणात् तान् क्लेशयितुं न इच्छति स्म। अतः सः तैः सह गन्तुम् अङ्गीकृतवान्। तस्य सङ्गृहीतुं किम् आसीत्? एकं कौपीनम्, आस्तरणं, तिस्रः शिलाः च एव। नृपः तं सादरं प्रासादं नीत्वा स्वादिष्टं भोजनं भोजयित्वा मृदुशय्यायाः व्यवस्थां कृतवान्। परेहनि प्रभाते स राजा तत्र आगत्य सादरं प्रणिपत्य तं पृष्टवान्, स्वामिन्, अत्र भवतः कृते सुखकरम् अस्ति किम्? सुखेन निद्राति किम्? साधुः प्रत्युवाच, राजन्, अत्र असन्तोषस्य किं कारणम्? अहं सर्वदा सुखी अस्मि। राजा उक्तवान् यत् तन्नास्ति स्वामिन्। वने त्वं
तासु शिलासु निद्रातुं क्लेशम् अनुभवसि खलु? वनस्यापेक्षया इदं प्रासादम् इयं शय्या च सुखप्रदं भवेत्, अत एव पृच्छामि। साधुः प्रत्युवाच, तत्र या शय्या आसीत् सा एव अत्रापि अस्ति, अत्र या शय्या अस्ति सा एव तत्रापि आसीत्, अतः मम सर्वत्र समानं सुखं वर्तते। मम निद्रायाः विषये वा मम सुखस्य विषये वा कस्यापि कामपि इच्छा नास्ति। स महीपालो पर्यङ्कं दृष्ट्वा विस्मितः जातः। सः अपश्यत् यत् शय्यायां तिस्रः शिलाः सन्ति। राजा सद्यः वीरासनं कृत्वा साधुं प्रार्थितवान्। अहो महानुभाव, तव महात्म्यम् अज्ञाय त्वां सुखयितुम् अहं त्वाम् अत्र आनीतवान्। अहं न जानामि यत् त्वं सर्वदा सुखावस्थायां भवसि, तथा एवं मूढतया प्रवर्तेऽहम्। क्षमस्व, माम् आशीर्वादं च ददासि। ततः सः साधुः स्वमार्गे गन्तुं राजा अङ्गीकृतवान् इति साधुकथा इत्युक्तवान् रमणः। अतः महात्मनः दृष्टौ स्वतन्त्रं जीवनमेव वास्तविकजीवनम् अस्ति किम्? इति भक्तः अपृच्छत्। तदा रमणः उक्तवान्, किं चान्यत्? बृहद्भवनेषु जीवनं कारागारजीवनमिव भवति। केवलम् अहम् उन्नतवर्गस्य बन्दी भवेयम्। यदा अहम् एवं क्षौमे उपविशामि तदा अहं कण्टकयुक्तशय्यायाम् उपविष्टः इव अनुभवामि। शान्तिः आरामः च कुत्र अस्ति? परेहनि तं क्षौमं निष्कासितं। तस्य स्थाने सामान्यक्षौमं प्रसारितम् आसीत्। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। यस्य इन्द्रियाणि सर्वथा इन्द्रियविषयेभ्यः निगृहीतानि सन्ति सः पारमार्थिकज्ञाने दृढः प्रतिष्ठितः भवति।